अस्मद्गुरुभ्यो नमः। श्री विष्णु अष्टोत्तर शतनामावली। ॐ ॐ अस्मद्गुरुभ्यो नमः। ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ नमो नारायणाय। श्रीमन्नारायणाय चरणौ शरणं प्रपद्ये। श्रीमते नारायणाय नमः। ॐ अग्रजाय नमः। ॐ अनिर्विण्णाय नमः। ॐ सदामर्षिणे नमः। ॐ लोकाधिष्ठानाय नमः। ॐ अद्भुताय नमः। ॐ सनातने नमः। ॐ सनातनतमाय नमः। ॐ कपिलाय नमः। ॐ कवये नमः। ॐ अव्ययाय नमः। ॐ स्वस्तिदाय नमः। ॐ स्वस्तिकृते नमः। ॐ स्वस्तये नमः। ॐ स्वस्तिभुजे नमः। ॐ स्वस्तिदक्षिणाय नमः। ॐ अरौद्राय नमः। ॐ कुण्डलिने नमः। ॐ चक्रिणे नमः। ॐ विक्रमिणे नमः। ॐ ऊर्जितशासनाय नमः। ॐ शब्दातिगाय नमः। ॐ शब्दसहाय नमः। ॐ शिशिराय नमः। ॐ सर्वरीकराय नमः। ॐ अक्रूराय नमः। ॐ पेसलाय नमः। ॐ दक्षाय नमः। ॐ दक्षिणाय नमः। ॐ क्षमिणाम्बराय नमः। ॐ विद्वत्तमाय नमः। ॐ वीतभयाय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ उत्तारणाय नमः। ॐ दुष्कृतिघ्ने नमः। ॐ पुण्याय नमः। ॐ दुःस्वप्ननाशनाय नमः। ॐ वीरघ्ने नमः। ॐ रक्षणाय नमः। ॐ सद्भ्यो नमः। ॐ जीवनाय नमः। ॐ पर्यवस्थिताय नमः। ॐ अनन्तरूपाय नमः। ॐ अनन्तश्रिये नमः। ॐ जितमन्यवे नमः। ॐ भयावहाय नमः। ॐ चतुरश्राय नमः। ॐ गभीरात्मने नमः। ॐ विदिशाय नमः। ॐ व्यादिशाय नमः। ॐ दिशाय नमः। ॐ अनादये नमः। ॐ भुवे नमः। ॐ लक्ष्मी नमः। ॐ सुवीराय नमः। ॐ रुचिराङ्गदाय नमः। ॐ जननाय नमः। ॐ जनजन्मदाय नमः। ॐ जनजन्मादये नमः। ॐ भीमाय नमः। ॐ भीमपराक्रमाय नमः। ॐ आधारनिलयाय नमः। ॐ धात्रे नमः। ॐ अधात्रे नमः। ॐ पुष्पहासाय नमः। ॐ प्रजागराय नमः। ॐ ऊर्ध्वगाय नमः। ॐ सत्पदाचाराय नमः। ॐ प्राणदाय नमः। ॐ प्रणवाय नमः। ॐ पणाय नमः। ॐ प्रमाणाय नमः। ॐ प्राणनिलयाय नमः। ॐ प्राणभृते नमः। ॐ प्राणजीवनाय नमः। ॐ तत्त्वाय नमः। ॐ तत्त्वविदे नमः। ॐ एकात्मने नमः। ॐ जन्ममृत्युजरातिगाय नमः। ॐ भूर्भुवस्सुस्वस्तुरवे नमः। ॐ ताराय नमः। ॐ शवित्रे नमः। ॐ प्रपितामहाय नमः। ॐ यज्ञाय नमः। ॐ यज्ञपतये नमः। ॐ यज्वने नमः। ॐ यज्ञाङ्गाय नमः। ॐ यज्ञवाहनाय नमः। ॐ यज्ञभृते नमः। ॐ यज्ञकृते नमः। ॐ यज्ञिने नमः। ॐ यज्ञभुजे नमः। ॐ यज्ञसाधनाय नमः। ॐ यज्ञान्तकृते नमः। ॐ यज्ञगुह्याय नमः। ॐ अन्नाय नमः। ॐ अन्नदाय नमः। ॐ आत्मयोनये नमः। ॐ स्वयं जाताय नमः। ॐ वैकानाय नमः। ॐ सामगानाय नमः। ॐ देवकीनन्दनाय नमः। ॐ सृष्टे नमः। ॐ क्षितीशाय नमः। ॐ नमो भगवते वासुदेवाय नमः। हरिः ॐ तत्सत्। यदक्षरं पदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते। हरि ओं तत्सत्।